आशुभ्राया तमस्विना स्वस्वागिरो दस्राजुषाणा युवकोः हव्यानि च प्रतिभृता भीतम् नाः प्रभामन्धाम् त्रिमध्यान्यस्तुलरम् गन्तम् हविषो भीतये मे यतो अर्यो हवानानि श्रुतम् नाः प्रभाम् रथो मनो जवायत्तिरोरजाम् सश्विना सरोजीः अस्मभ्यम् सूर्यावसूयानः अयम् भयद्वाम् देवया भुवद्रीरोध्वो विभक्ति स्वसुद्युवभ्याम् आवल्गो विप्रावृजीत हव्यैः चिरितम् भयद्वाम् भोजनम् वस्तिन्यत्र ये महिष्वन्तम् विलोकम् यो वामोमानम् दधते प्रियस्सन् उदत्यद्वाम् जुरते अश्विना भूत्यवानाय प्रतीत्यम् हविर्धे अधियद्वर्पयितवोदिधत्तः उदरत्यम् भुज्यमश्विना सखायो मध्ये जहुर्द्रेवादस्समुद्रे निरेम्बर्णधरा वायो युवाकोः मृगाय छिज्यसमानाय शक्तमुदश्रुतम् सजमे हूयमाना दाभ्यामबिन्वतमपो नस्पर्यम् जिच्छक्रश्विना सजीवि येन स आरुञ्जलते सूक्तैरग्रे बुधानबुडसाम् सुमन्माः इषादम् वर्धदभ्यापयोभिर्यूयम् पात स्वस्तिभिः सदा नः आवाम् रसोरोदसी मद्भानो हिरण्ययो वृषभिर्जात्मस्वैः घृतवर्तनिः पविभिरुचानयिषाम् बोढा नृपतिर्वाजिनी वान् सभप्रधानो अभिमन्त्रभूमा त्रिमन्धुरो मनसा जातुयुक्तः विशो ये न गच्छथो देवयन्तीः पुत्रा चिद्याममश्विना दधाना स्वस्वा यशसाया तमर्वाग्रस्रा निधिम् मधुमन्तम् पिबातः विभाम्रसो बद्ध्वा आयादमानोऽन्तान् दिवो बाधते वर्तनिभ्याम् युवश्रियम् परियोषा वृणीतसूरो दुहिता परीतज्ञायाम् यद्दे भयन्तमवधस्वजीः परिघ्रन्तमो मना वाम्बयोगात् यो हस्य वाम् रधिरावस्तभुस्रारथो युगानः परिजाति वर्तिः तेन नश्वयोरुढसोऽव्योष्टौ न्यश्विनावहतम् यज्ञे अस्मिन् नरा गौरेव विद्युतम् दृढाणास्माकमद्यसमनोपजातम् रुद्राहिवाम् मतिभिर्गवन् देवामन्ये नियमन्दे भयन्ताः युवम् भुज्यमवविद्धम् समुद्रमुदोहधुरर्नसो अश्रीधानैः अतत्रिभिरश्रमैरव्यतिभिर्दंसनाभिरश्विना पालयन्ता नो मेहभवाशृणतम् युवानायाधिष्टम् भक्तिरश्विनाभिरावत् धत्तम् रत्रा निगरतम् च सूरीन् यूयम् पात स्वस्तिभिः सदा नः आविश्ववाराश्विनागरम् नः प्रतस्थानमवाजिवाम् पृथिव्याम् अशो न वाजीषु न पृष्ट्वादायत्ते ध्रुवसेनयोनिम् शिषक्तिसावाम् सुमतिश्च निष्ठातापि घर्मो मनोजो दुरोणे यो वाम् समुद्रान् सरिदपि वर्ते तग्वाचिन्न सुविदा युगानः निस्थानान्यश्विना दधाते दिवो जह्वीष्वोषधीषु भिक्षु निपर्वतस्य मूर्धनिधरम् ते सञ्जनाय दातुषेवहन्ता च निष्टम् देवावोषधीष्वप्सु यद्योग्याः
पुरो निरत्रादतकौन्या अस्मे अनुपूर्वाणि चक्षुर्युगानि सुषुभांसाजिदस्विना पुरोऽन्यभिब्रह्माणि चक्षाधे ऋषीणाम् प्रजातम् परमाजनायास्मे वा वस्तु सुमतिश्च निष्ठा यो वाञ्जज्ञो ना सत्या हविष्मान् कृतब्रह्मादमजो ओ भवादि उपवप्रजातम् परमामधिष्ठविवा ब्रह्माण्डिरिच्यन्ते युवभ्याम् यम् मनीषा यमश्विनागीरिमांसो वृत्तिम् रेषणायुषेताम् इमा ब्रह्माणि युभयोर्न्यग्मञ्जूयम् पात स्वस्ति सदा नः नपस्वसुरो नग्जीहीते ऋणक्ति कृष्णेरारुराजपन्था अश्वामघागो मघावाम्बुरे मदिवानक्रम् सर्वमस्मद्यूयोतम् उपायानम् दाशुरे मत्या जलसेन वाममश्विनामहम् यजुतमस्मदनि राममी वाम् दिवानक्रम् माध्वीत्रासीताम् नः आवाम्दशमवस्याम् ज्योष्टौ सुम्नाजवो वृषणो वर्तयन्तु स्योमागवस्ति मृतयुग्भिरश्वैरास्वीनापसुमन्त्रम् वहेथाम् आम्रसोऽनुपति अस्ति बोधात्रिवसुमा आनयेनाना सत्योपजातमभियद्वाम् विश्वस्योदिगादि युपञ्च्यमानम् जरसो मुमुक्तम् निवेदवभूभधुरासुमस्वम् निरङ्गसस्तमसस्पत्तमद्रिम्भुरम् श्रीधिरेधातमन्तः इयम् मनीषा इयमश्विनागीरिमांसु वृत्तिम् रेषणायुषेथाम् इमा ब्रह्माणि युभयोर्न्यग्मञ्जूयम् पात स्वस्तिभिः सदा नः आगोमतानादत्यारथेनाश्वावदा पुरुश्चन्द्रेण जातम् अभिवाम् विश्वानियुतः सजन्ते स्वार्घया सुजातन्वा शुभाना आनो देवेभिरुपजातपर्वाक्सजोषसाना सत्यारथेन युवो दिनः सख्या विद्यानि समानो बन्धूनुतपस्य वित्तम् उदुस्तोमासो अश्विनोरभुद्रञ्जामि ब्रह्माण्डस्य देवीः आविवासन् रोदसीधे मे अच्छाविप्रो न सत्या विभक्ति विचेदच्छन्द शिरा भुराधः प्रभाम् ब्रह्माणि कारवो भरम् ते ऊर्ध्वम् भानुम् सविता देवो अश्रे बृहदग्नजः सविधा जरन्ते आपश्चादान्ना सत्या पुरस्तादाश्विनायातमधरादुदक्तात् आविश्वतः पाञ्च जन्येन राजा रूयम् पात स्वस्तिभिः सदा नः अचारे परमस्पारमस्य प्रतिस्तोमम् देवयन्तो दधानाः पुरुदम् सा पुरुतमा पुराजामर्त्या हवते अश्विनागीः न्यप्रियो मनोषः सा दिवोताना सत्यायो यजते वन्दते च अस्मीतम् मध्वो अश्विना उपाकाम्बोचे विदधेरुत्रयस्वान् अयेव यज्ञम् पथामो राणा इमाम् सो वृक्तिम् रेषणाजुरेथाम् सृष्टिवे प्रेषितो वामबोधे प्रतिस्तो वैर्धरमानोपदृष्टः उपत्यावह्नी गमतो विषम् नवरक्षोहणा संभृता वेलुपाणि सबन्धाम् जग्मतमत्सराणि मानो मध्येष्टवागतम् शिवेन आपश्चादान्नात्या पुरस्तादाश्विना जातमधरादु दत्तात्
पाञ्चजन्येन राजा यूयम् पात स्वस्तिभिस्तदा नः इमा भूपाम् दिविष्टय उस्राः वन्दे अश्विना अयम् वामग्ने वासे सजीवसूविषम् विषम् हि गच्छतः इमम् चित्रम् ददधर्भोजनन्न राचोदेताम् सुहृतावते सर्वाग्रथम् समानसा नियच्छतम् पिबतम् सौम्यम् मधु आयातमुपभूरथम् मध्वः पिबतमश्विना दुग्धम् पयो वृषणाजेन्यावसूमानो मध्यष्टमागतम् अश्वासो देवामुपदासुरो गृहम् युवाम् दीयम् दिवृद्धरः क्षोजभिर्नराहये विरश्विना देवाजातमस्मयु अधारजन्तो अश्विना वृक्षसजन्तसूरयाः कायम् सतो भगवद्भ्यो ध्रुवम् यतच्छर्दिरस्मभ्यम् नासत्या प्रये यजुरविकासो रथा इवर्भाता रोजनानाम् उदस्वेन समदासूचुपुर्नरभुदक्षीयन्दिसुक्षीणिम् यो उदाभोदिविचारतेनाविष्कृण्वानामहिमानमागात् अपद्रुकस्तमा वरदुष्टमङ्गीरस्तमापत्या अजीगः महेनो अद्य सुविराज बोद्धुडो महे सौभगायप्रयन्धि चित्रम् विरयम् यशसम् धेयस्ते देविवर्तेषु मानुविश्रभस्यम् एतेत्ये भानवो दर्शदाजाश्चित्रावृषसो अमृता सागुः जनयन्तो दैव्यानि वृदान्या वृणन्तो अन्तरिक्षाव्यरस्तुः ेरास्यायुजानापरागात्पञ्चक्षितेर्परि सद्यो जीगाति अभिपश्यन्ती मयुना जनानाम् दिवो दुहिताभुपरस्य पत्नी वाजिदेवती सूर्यस्य योडाचित्रामघाराजयी सेवसूनाम् निर्दिष्टुता जनयन्ति मघोर्जुरावृच्छति वह्निभिर्गृणाना प्रतिद्युता नाम ऋषासो अश्वास्तित्रा दृश्रन्नृषसम्पहन्तः जाति शुभ्रा विश्वविशारथे न दधा दिरत्नम् विधते जनाय सत्या सत्येभिर्महति महद्भिर्देवी देवेभिर्यजता यजत्रैः रुजदृढा निगतदुस्त्रियाणाम् प्रतिकामपुरसम् वावसन्त नो नो गोमद्वीरबद्धे हिरत्नमुषो अश्वावत्पुरुभोरो अस्मे मानो बर्हिः पुरुषदा निलेकर्यूयम् पात स्वस्तिभिस्तदा नः उदज्योतिरमृतम् विश्वजन्यम् विश्वानस्त पिता देवो अश्रेत् क्रत्वा देवानामजनिष्टचक्षुराविरगर्भुवनम् विश्वमुदाः क्रमे पन्था देवजाना अदृष्टन्नवर्धन्तो वसुभिरिष्कृतासः अभूजुगेतुर्दपुरस्तात्रजीत्यागादधीहन्येभ्यः तानीतहानि बहुलान्या सञ्ज्ञा प्राचीनमुदिता सूर्यस्य ततः परिचारजीवाचरञ्जुषो ददृक्षेण पुनर्यदीव तजिद्देवानाम् दधमाद आसन्नृतावारः क्रमजः पूर्जासाः गूढम् ज्योतिः पितरो अन्वविन्दन् सत्यमन्त्राजनयन्नुषासम् समानपूर्वे अधिसङ्गदासः सञ्जान तेन जातम् ते मिथस्ते ते देवानाम् नवीनन्ति व्रतान्यवर्धन्तो वसुभिर्यादमानाः प्रजित्वा सोमैरेण देवतिष्ठा बृहद्बुधः सुभगे दुष्टुवांसाः
गवान्नेत्री वाजपत्नेन भूच्छोषस्तु जाते प्रथमाजरस्व येषा नेत्री राधसूनृतानामुदा गुच्छन्तीभ्य देवतिष्ठैः दीर्घसुरम् रजिमस्मे दधानायूयम् पात स्वस्ति विश्वदानः उपोरुचे युवरजन्मजोषा विश्वम् जीवनम् रसुभन्ती जराजीः अभूरग्निस्वविधेमानुषा नाम गर्जोदर्बाधमानाकमांसि विश्वम् प्रतीति प्रसाबुदस्थादृशद्वासो बिभ्रति शुक्रमस्वैत् हिरण्यवर्णासुरसेगतम् भगवाम् माता नेत्यह्नामरोचि देवानाम् चक्षुःसुभगावहन्ति श्वेतम् नयन्ति सुधृतीकमस्वम् उषाभिरत्नभिर्व्यक्तामघाविश्वमनुप्रभूता अन्ति वामादूरे अमित्रमुच्छोर्वीम् गव्योतिमभजम् कृधिनः यावयद्वेषाभरावसूरिचोदय राधो गृणते माघोनि अस्ते श्रेष्ठेभिर्भानभिर्विभाष्युषो देवित्प्रतिरन्ती रायोः इषम् च नो दधति विश्ववा देवो मदस्वा भद्रवत्सराधाः यान्त्वादिवो दुहितर्वर्धयन्त्युषस्तु जाते सास्मासूधारयिमृष्टम् बृहन्तम् योजम् पात स्वस्तिभिस्तदानः प्रतीकेतमप्रथमादृश्वरन्धोर्ध्वास्याञ्जयो विश्वयन्ते उषो अर्वाचा बृहदार्थे ज्योतिष्मदा वाममस्मभ्यम् वक्षि प्रतीशीमग्निर्जरदे समिद्ध प्रतिविप्रासो मतिभिर्गृणन्ताः उषाया दिज्योतिषापाधमाना विश्वामांसिद्धापदेवी एता भूत्या प्रत्यादृश्वम् पुरस्ताज्योतिर्यच्छन्ति ऋतो विभातीः अजीयन् सूर्यम् यज्ञमग्निमपाचीनम् तमो अगाधजुष्टम् अचेदिवो दूहिता मघोनि विश्वे पश्यन् दृढम् विभाति आस्थादृढम् स्वसया युज्यमानमायमस्तादस्तुयुजो वहन्ति प्रतिद्वाद्यसुमनसो बृहन्तास्माकासो भगवानो भयम् च विल्विलायध्वमृषसो विभातीर्यूयम् पात स्वस्तिभिस्तदानः यूषामपच्छा आजनानाम् पञ्चक्षितीर्मानुषीर्बोधयन्ति सन्द्रग्भिरक्षभिर्भानुमश्रेद्विसोर्योदसी चक्षसावः व्यञ्जते जिवो अन्तेष्वक्तोऽन्विसोमयुक्तावृषसो यदम्बे सन्ते कामस्तमावर्तयन्ति ज्योतिर्यच्छन्ति सवितेव बाहू अभूजुषा इन्द्रतमा मघोऽन्यजीरनसुविदायश्रमांसि दिवो देवी दुहिता दधात्यङ्गीरस्तमासुकृते वसूनि कामजुषो राधो अस्मभ्यम् रास्त्वयावस्तोतृभ्यो अरदो गृणाः यान् त्वा जगद्वृषभस्यारवेण दृढश्चरसो अद्रेरौर्णोः देवम् देवम् राधसे चोदयन्त्यस्मद्यक्सूनृता जीरयन्ति युच्छन्ती नः सनये धियोधारूयम् पात स्वस्तिभिस्तदानः प्रतिस्तोमेभिरुषसम् वसिष्ठाभिर्भिर्विप्रासप्रथमा बुध्रन् विवर्तयन्ती व्रजसी समन्ते आविष्टम् हरीम् भुवनानि विश्वा
एकास्यानाम् यमाजर्तधाना गोद्भीतमोज्योतिषोषा बोधि अग्रणेति युगतिरग्रजाना प्राचीकितत्सूर्यम् यज्ञमग्निम् अश्वावतीर्गोमातीर्नपुषासो वीरवतीश्वदमुच्छन्तु भद्राः घृतम् दुराराविस्तत प्रपीतारूयम् पात स्वस्तिभिस्तदानः भद्रम् नो अपि वादयमनाः ओ हरिः ओ प्रत्यो अनर्श्यायत्यो उच्छन्ति दुहिता दिवः अभोमहिव्ययदिषक्षासेतभोज्योतिष्कृणोति सूनरीः उदश्रिया सृजते सूर्यस्तराङ्गुद्यन्नक्षत्रमज्जिवत् तवेदुषो व्यभिसूर्यस्य च सम्भक्तेन गमेमहि प्रतित्वा दुहितर्दिवपुषो जीवा भुत्महि यावहसि पुरस्पार्हम् वनन्वजिलद्वन्नदासुषेमयः उच्छन्दीया कृणोति मङ्गलामये प्रणखेते विश्वदृशे अस्यास्ते रत्नभाज जीवने भजनम् श्याम मातुर्न सूनवाः तच्चित्रम् राधा भरोषो यद्दीर्घश्रुत्तमम् यत्ते जिवो दिहितर्मर्तभोजनम् तद्रा स्वभुरगामहै श्रवस्सूरिभ्यो अमृतम् वरत्वरम् वाजाङ्गस्मभ्यम् गोमरः चोदयित्री मघो नः सूनुदावरत्युषावच्छलभसृजाः इन्द्रावरुणादिवमध्वराय नो विसेजनायमहि सर्म गच्छतम् दीर्घप्रायज्युमनियोपनुष्यति वयम् जायेमृतनासुदूढ्याः सम्राडन्यस्वराडन्य उच्यते वाम् महान्ताविन्द्रावरुणा महावासु विश्वे देवासम्बलम् दधो अन्वपाम् खान्यन्दमोजसा सूर्यमैरयतम् दिवि प्रभुम् इन्द्रावरुणामदे अस्य वायुनो बिम्बदमभितः पिम्बदन्धियाः युवा विद्युत्समृतना सुबन्धायो युवाम् क्षेमस्य प्रसवे विरज्ञवः ईशानामस्व उभयस्य कारवलिन्द्रावरुणा सुरवाः वामहे इन्द्रामरुदायमानीश्वाजातानि भुवनस्य वन्दना क्षेमेण मित्रो वरुणन्दुपस्यति वरुद्धिरुग्रस्वभमन्यजीयते महे शुल्काय वरुणस्य न त्विरमोजामिमाते भवस्वम् अजामि मन्यश्वधयम् तमादिरद्दभ्रेभिरन्यः प्रवृणोति भूजसः न तमम् गो न दूरितादिवद्वयमिन्द्रावरुणा न तपः कुतश्चन यस्य देवा गच्छथो भीतो अध्वरम् न तम् वर्तस्य न ते परिहृदिः अर्वाङ्गलादीव्येनापसागतम् शृणुतम् यदि वेजुजोषधः युवोर्हितख्यमुदवाजाप्यम् माधीकमिन्द्रावरुणानि यच्छतम् अस्माकमिन्द्रावरुणा भरे भरे पुरोजोधा भवतम् कृष्ट्योजसा यद्भाङ्गवन्तमुभये अध स्मृतिरस्तोकशरणायस्य साधिषु अस्मेदिन्द्रो वरुणो मित्रो अर्जमाद्युम्नम् गच्छन्तु महिधर्म सप्रसाः अभद्रम् ज्योतिरदीतेरृतारुधो देवस्य श्लोकम् सवितुर्म नामहे युवान्नरापस्य मानासाप्यम् राजा रव्यन्तः पृथुपर्षवोयोः दासा च वृत्रा हतमार्याणि सुदासमिन्द्रावरुणावदावतम् यत्रा
समयन्ते यदद्वजोजस्मिन् नाजा भव जनप्रियम् यत्राभयन्ते भुवना स्वदृशस्तत्रालयिन्द्रावरुणाधिमोचनम् सम्भूम्या अन्ताध्वजिराधृक्षतेन्द्रावरुणाधिविघोष आरोहते अस्तर्जनानामुपमामलादयोर्वागवसाहवनश्रुतागतम् इन्द्रावरुणाधनाविरप्रतिभेदम्बन्दात्मसुदासमावतम् ब्रह्माण्येकाम् शृणुतम् कवीमणि सत्यादृत्सू नाम भवद्भ्रोहीतिः इन्द्रावरुणाभ्यातपन्दिमाघान्यो वरुणापरादयः युवम् किमस्व उभयस्य राजदोघस्मानोपतम् पार्ये दिवि युवाङ्घवन्त उभयादराजिनम् चमस्वरूनम् च साधये यत्र राजाभिर्दशभिर्निबाधितम् प्रसुदा समावतम् कृत्सुभिः सह दश राजानः समीता अयज्जवस्तुदा समिन्द्रावरुणानयूयुधो सत्यानृणामत्मसदामुपस्तुतिर्देवाजे राम भवन्ते बहूरिषु दासराज्ञे परियक्ताय विश्वतः सुदासामिन्द्रावरुणामशिक्षणम् श्रित्यम् च यत्र नमासाकपर्दिनो धिया धीमन्तो असबन्धकृत्सवः वृत्तान्यः स विधेषु जिघ्नते व्रतान्यो अभिरक्षते सदा कवामेवामृणासु भक्तिभिरस्मेन्द्रावरुणा शर्मा यच्छतम् अस्मेन्द्रो वरुणो मित्रो अर्जमाद्युम्नम् यच्छन्तु महि शर्मसप्रथाः अभद्रम् ज्योतिरजीतेरृतावृधो देवस्य श्लोकम् सभितुर्मनामहे आवाम् राजानामध्वरेव धृत्याभिरिन्द्रावरुणानमोभिः प्रवाम् घृताजीवाक्वोदानामहित्मनाविषूरूपादिगाति युवो राष्ट्रम् गृहलिन्दौर्यौ सेतुः परिणो हे नो वरुणस्य विद्यावरुणमिन्द्रः कृणवधु लोकम् कृतन्नो यज्ञम् विदधे सुचारुम् कृतम् ब्रह्माणि सूर्यु प्रशस्ता उभो रयद्देवजूतो नये प्रणस्पार्गाभिरूतिभिस्तिरेतम् अस्मेन्द्रावरुणा विश्ववारम् रयम् धत्तम् वसुमन्त्रम्बुरक्षणम् प्रजाहारित्योदयदेवसूनि अयमिन्द्रम् वरुणमष्टमेके प्रावत्तोकेतनजेतु जाना सुरत्नासो देवदी लिङ्गमेव यूयम् पात स्वस्तिभिः सदा नः ृषदीयामन्वरुष्टतापधीये स्वर्धम् देवाभूते बहूजे आत्मजेषु ध्वजेषु दिव्यभः पदम् युवन्तान्निन्द्रावरुणा पवित्रान्भरम्बराः सर्वाभिषूजः आपश्चिद्भिः स्वयसदस्वरस्तु देवीरिन्द्रम् वरुणम् देवराधु कृष्टीरण्यो धारजधि प्रवित्ता वृत्राण्यो अप्रतिनीहन्ति स सुकृतर्विदजिलसुभोताजादित्यसवसावाम् नमस्वान् आववर्तदवासेवाम् भवेष्मानसदित्वराज प्रयस्मान् इयमिन्द्रम् वरुणमष्टमेधीप्रावत्लोकेतनजेतू जाना सुरत्रासो देववी लिङ्गमेव यूयम् पात स्वस्तिभिः सदा नः
धीरात्मस्तराजनोम शिवस्तंभरोदी दुर्वी प्रागृष्णे नक्षत्र प्रदच्च भूम उदस्वयान्वा कदान्वान्वरूणे भुवानि किं मे हव्यमृणानोकम् सुमना अभिख्यम् निच्छेदेनो वर्णधिदृक्षूपो ये विदुषो विवृच्छम् समानमिन्मे कालशिलाभयम् फलोभ्यम् वरो नो गृणीते किमाग आदवर्णज्येष्ठम् यत्सोदानन्दिघान्तधिदघायम् रतम् मे वोचो दुर्लभस्वधावो वत्त्वा मेनानमसा दुरजीया अवद्रुभ्राणि विद्यासजानो भया भयम् च कृपातनुधीः अवराजन्पशुर्भन्नतायम् सृजा भत्सन्नताम् नोपसिष्ठम् न सस्वो दक्षो वर्णन्निर्भीत गो अतिः अस्तिज्याजान्करीयसौभारे स्वप्नस्तने दृतस्य प्रयोता अरम् दासो न मीरुहे करान्यहम् देवाजभो नयेनागाः अचेतयदचितो देवो अर्योगत्सम् राजे कवितरोजुनादि अयम् सुदुभ्यम् वर्णस्वधामो हृदिस्तो उपसृतस्थितस्तु सन्नाक्षे मे सुयोगे नोऽस्तु यूयम् पात स्वस्तिभिः सदा नः रदर्थोऽवरुणः सूर्याजप्राणाम् दिशमुद्रिया नदीनाम् सर्गो न सृष्टो अर्वधीर्दायम् चकार बहिरवणीरभ्यः आत्मा देवादोरजानीनोत्तसन्नभोदनिर्गशेषभान् अन्तर्महीभिरतिरोदसीमे विश्वा ते धामवरुणप्रियाणि पदिष्टसो वरुणस्य स्मदिष्टा उभे पश्यन्ति रोदसीस्मेः ऋतावानः कवयो यज्ञधीराः प्रचेतसो नैषयम् तमन्म उपाच मे परो नो मे धीरा यत्रिस्तप्तनामाज्ञा बिभर्ति विद्वान् पदस्य गुह्यानवोचद्युगाय विप्रभुपराय शिक्षन् तिस्रोद्या बोलीता अन्तरस्मिन् तिस्रो भूमिराष्ट्रद्विधानाः कृतो राजावरुणश्चक्रजेतम् दिविप्रेङ्खम् हिरण्ययम् सुभेदम् अवसिन्धम् वरुणोद्यौरीवस्ताद्रतो न श्वेतो मृगस्तु विष्माल गम्भीरसम् सोरजसो विमानस्वभारक्षत्रस्वरो अस्याजा यो भृणयादिकृषे जानो वयम् स्यामवरुणे अनागाः अनुव्रतान्यदीतेर्गृहन्तो यूयम् पात स्वस्तिभिः सदाः प्रसुन्ध्यवाम् वरुणाय प्रेष्ठामृषे भरस्व यदीवर्वाङ्करदेयरत्नम् सहस्रामघम् मृषणम् बृहन्तम् अधान्मस्य सन्दृशम् जघन्वा नग्नेरणीकम् वरुणस्य मंसि ्यदस्मन्नधिपाहुअन्धोऽभिभाववर्धृषये नीयात् आयद्रुगा भवरुणश्चनाभम्रयत्स मुद्रवीरया भवध्यम् अधियदपांश्वभिश्चराभवप्रेक्षैङ्खया वहै सुभेदम् वसिष्ठम् भवरो नो नाव्याधादृशिम् जगारस्वभामोभिः श्रोतारम् विप्रस्तुतिगणपे अह्नाम् चान्नुद्यावस्तरन्यानुषाः वा अत्यानीनौ सख्या बभूभस्तदामहे यदा पुराचीत्
निहन्तम् मानम् वरुणस्वधाम सहस्रद्वारम् जगमा गृहन्ते ृणवत्सघाते मादयेन स्वनन्दो दक्षिणभुजेमयन्द्रेष्वामिप्रस्तु वदेवभूतम् ध्रुवासुक्षीरक्षयन्तो व्या अस्मत्पाशमोचत् अभोवन्वारादीते रूपस्थाद्यूयम् पाद स्वस्तिभिस्वदानः भोर्वर्णमृण्मयम् गृहम् राजन्नहङ्गमम् मृगासुक्षत्वमृणय जरेमि प्रस्फुरणीवर्जयन्नध्मातो अद्रिवः मृगासुक्षत्वमृणय यत्त्वः समवदीनः प्रदीपम् जगमासुते मृगासुक्षत्वमृणय अपाम् मध्ये तस्थिवाम् सङ्कृष्णाविदज्जरितारम् मृगासुक्षत्वमृणय यत्किञ्चेदम् वरुणदैवेदनेभिद्रोहम् मनुष्यास्तरामसि अतिदीयत्तव धर्मायो विभवमानसस्वादेन सो देवदीरिणः ीलयासुजायोदर्यभिर्मधूमन्दस्तुदासाः बहवाजो निजितो याह्यच्छापिपादस्यान्धसोदराय ईशानाय प्रभूतिम् यसा रक्षुतिम् सोमम् श्रीमास्तुभ्यम् वायो कृणोषितम् वर्तेषु प्रशस्तम् जातो जातो जायते भाज्यस्य रायेऽयम् यज्ञभूरोदधीमे राजे देवी धिषणाधादिदेवम् अध वायुम् नियुतस्वश्च तस्वाप्रस्वेतम् वसुधिरिम् विवेके उच्छन्नृगतस्विनाभिप्रावृज्योतिर्विदुर्दीध्यानाः गव्यन्दिदोर्वमुषिजो विभवोऽस्ते रावणप्रतिवस्वस्वरापाः ते धनते नवनसादीध्यानाश्वेन युक्ता सक्रतो नावहन्ति इन्द्रवायोगीरवाहम् रथम् वामीशानयोरभिवृक्षस्वजन्ते ईशानासो ये दधते स्वम् भोगोभिरस्वेभिर्वसुभिर्हिरण्यैः इन्द्रवायुसूरयो विश्वमायुरर्वद्भिर्वीरैः स्मृदनासुदस्युः अर्वन्तो नस्रवसोऽभिक्षमाणा इन्द्रवायु सुष्ठुभिर्वसिष्ठाः आदयन्तस्वदेहुवेमयूयमानस्वस्तिभिस्तदानः ूर्येणूतानतभाज गोपामासश्च पाथस्वरदशपूर्वीः इन्द्रवायोरुष्टुजगमाव्यानामाद्भिकमीष्टेषुमिदम् जीवो अन्नाङ्गयुवृधस्व मेधा श्वेतस्येनक्तियतामभिश्रीः हे वायवे समानसोऽपितस्थर्विश्वेन्नरस्वपत्यादि चक्रुः यावत्तरस्तन्वो यावदो जोजावन्नरश्चक्षधारीध्यानाः शुचिम् सोमम् शुचिपापादमस्मे इन्द्रवायु सदम् बर्हिरेदम् निजुपानानियुतस्पार्गवीरा इन्द्रवायु सरथम् जातपर्वाक् इदम् विभा प्रभेदम् मध्वो अग्रमथ प्रेदाना विभो मुक्तमस्मे याम् सदम् नियुतो या सहस्रमिन्द्रवायु विश्वराश्रम् ते आभिर्यातम् सुविदत्राभिरर्वात्पादम् न राप्रतिभृतस्य मध्वाः
अर्वन्तोनस्रवसो भिक्षमाणायुन्द्रवायोषकृतगर्भशिष्टाः वादयम् दस्वदेहुवेव यूयम् पात स्वस्तिभिस्तदानः आवायो भूषद्विपानः सहस्रम् तेजीरो विश्ववार उपो ते अन्धो मध्यमयाभिस्य देवदधिते पूर्वपेयम् प्रसोता जीरो अध्वरेष्वस्तात् स्वमिन्द्राय वायवेऽपि बध्यै प्रयद्वाम् मध्वो अग्न्यम् भरम् यद्भर्यवो देवयम् तस्वजीभिः प्रजाभिर्यासीदास्वाम् समर्था निजद्भिर्वायभिष्टये दुरो मे इन्द्रोदयम् सुभोज संयमस्वनि वीरङ्गव्यमस्वयम् च राधाः देवायव इन्द्रमादनासा देवासो निरोदनासो अर्यः हन्तो वृत्राणि सूरिभिश्चामदा सह्वांसो युधानृभिरमिन्द्रान् आरो निर्भिः सदनीभिरध्वरम् सहस्रिणीभिरुपयाहि यज्ञम् आयो अस्मिन् समने मादयस्व यूयम् पादस्वस्तिभिस्तदानः सृजिनस्तमन्नवजातमध्येन्द्राग्निवृत्रहनयुषेधाम् उभायाम् सुखवाजो हवीमिताभाजम् सद्यभूषते ज्येष्ठा नाहि भूतम् साकम् वृथासवसासु सुभांसा क्षयम् तौ रायो यवसस्य भूतेः कृङ्गम् वाजस्य स्थवीरस्य कृष्वेः उपो हयद्विदनम् वाजिनो गुर्धिभिर्विप्राप्रमादिमिच्छमानाः अर्वम् तो न काष्ठाम् न क्षमाणा इन्द्राग्निजोहुवतो नरस्ते येभ्यर्वप्रमजिमिच्छमान ईष्टेरयम् यशसम् पूर्वभाजम् इन्द्राग्ने वृत्रहणा सुभद्रा प्रणो लव्येभिश्चिरतम् देष्णैः संयन्महेमि धती स्पर्धमाने लोदुजासूरसातायते अदेवयम् विदधे देवयुभिः सत्रातम् सोमसुराजनेन इमा मृदुसोमसुतिमुपनयेन्द्राग्ने सोमनसाय जातम् नो सिद्धिपरिमम् नाथे अस्मानाभाम् सस्वद्भिर्ववृतीयवाजैः सो अग्नयेनानमसा समिद्वोच्छामित्रम् वरुणमिन्द्रम् वोचेः यत्सीमाकश्च कृमा तत्सुमृगतदर्यमादीति शिश्रसन्तु एता अग्नाशुषानास इष्टेर्युवोत्सदाभ्यस्यामवादानि नेन्द्रो नो विष्णुर्मरुदः परिख्यम् यूयम् पादस्वस्तिभिस्तदानः सुजियम् पामस्य मन्वानयिन्द्राग्ने पूर्यस्तुतिः अभ्राद्दृष्टिरीवाजिनि सुहृतम् च ऋतुर्हवमिन्द्राग्नेवनतम् धियाः ईशानाविप्लतम् धियाः मापत्मायनो नरेन्द्राग्नेमाभिषस्तये मानोरीरथतम् दिले इन्द्रे अग्नानमो बृहत्सु व्यक्तिमेरयामहे धियाधेनाः अवश्यमाः ैरतयित्थाभिप्रासभूतये सपाधो वाजसातये ताङ्गेर्भिर्विपन्यवप्रयस्वन्तो हवामहे मेधसा दासनिश्वः इन्द्राग्ने अवसागतमस्मभ्यम् दर्शणी सह मानो दुःसंसीषत नागस्य नो अरारुणोधोर्तिः प्रणङ्मत्यस्य इन्द्राग्ने सर्म यच्छतम्
गोमद्भिरण्यपद्मसुजद्वामस्वापदीमहे इन्द्राद्धीतद्वामेव हि यत्सोमासुरेन्द्राग्नीरजोहवुः सप्तीवन्द्रासपर्यवाः मुक्तेभिर्वृत्रहन्तमाजामन्दानाशिता गिरा आङ्गूहैराविवासतः विद्वृषम् संवर्धम् दुर्विद्वाम् संरक्षस्विनम् आरोगम् हन्मनाहतमुदधिम् हन्मनाहतम् सिन्धूरन्याः ये सरस्वती नदीनाम् सुधिर्यदि गिरिभ्यासमुद्रात् राजस्ते भुवनस्य भूरेर्धृतम् पयो दुर्हेनाहुराज सवावृधेनर्योजोषनाथमृढासुषुर्वृषभो जिज्ञासु समायिनम् मघवद्भ्यो दधादिवि सादये तन्वम् मामृजीत उदस्यानः सरस्वती जुषानोपस्रवत्सुभगा यज्ञे अस्मिन् राजायुजाजिदुत्तरासखिभ्यः इमायुष्मानायुष्मदानवोभ्यप्रति सोम् सरस्वतियुधस्व तव सर्वम् भृजत मे दधानामुपस्थेयामधरणम् न वृक्षम् अजमूते सरस्वतिवसिष्ठो द्वारा कृतस्य सुभगे व्यावः स्वस्तिभिः सदा नः बृहदु गायिदेवरो दुर्जानदीनाम् सरस्वतीमिन्माहजातु व्यक्तिभिः स्तोमैर्वधिष्ठरोदी उभे यजते महिला शुभ्रे अन्धसि अधिक्षियन्ति भूतवाः ोत्सघातोदराधो मघोनाम् भद्रमिद्भद्राग्रेण भत्सरस्वत्यकवादी चेदति वादिनीपति मदग्निवत्सु बाना च वसिष्ठवत् विनीयम् तोऽन्वग्रवः पुत्रीयम् तस्सुदानवः सरस्वन्दम् भवामहे एते सरस्वभूर्मजो मधूमन्दो घृतस्तुताः एभिर्नो गिता भव दीपिवांसम् सरस्वतस्तमम् जो विश्वदर्शतः भक्षीमहि प्रजाविषम् यज्ञे पृथिव्यानो यत्र देवयवोमसन्ति इन्द्राजयप्रथमानानि सन्देहमन्मदाय प्रथमम् वयश्च आदेव्यामहे वाम् त्रिबृहस्पतिम् नो महासघायः यथा भवेम मेरुहे अनागाजो नो दातापरापदः पिदेव तमुद्येक्षम् नमसाभिः सुदेवम् ब्रह्मनस्पतिम् गृणीते इन्द्रम् श्लोको महिलेव्यस्तिरक्तो ब्रह्मणो देवकृतस्य राजा सदानो योनिम् तदतु प्रेष्ठ बृहस्पतिर्विश्ववारोजो अस्ति कामो राजस्वीर्यस्य तम् धात्पर्णम् नोमतिसहस्रतो अरिष्टान् ृतासः पुराजाः शुचिक्रन्दम् व्यजलम् वस्यानाम् बृहस्पतिमनर्वाणम् मुवेन तम् सद्मासो अरुणासो अस्वा बृहस्पतिम् सह बाहो वहन्ति स
सहस्तित्यस्य नीलवत्सरत्वम् नभो न रूपमरुणम् वसानाः स हि सुरेश्वरवत्रस्त सुन्दर्हिरण्यवासीनिरस्पृशाः बृहस्पतिस्वश्वा वेदविश्वः कुरु सखिभ्यः सुतिम् करिष्टः देवी देवस्य रोदसी जनित्री बृहस्पतिम् वा वृधतुर्महित्वा दक्षायाय रक्षता सखायब्रह्मणे सुतरा सुगाधा यम् वाम् ब्रह्मणस्पते सुभित्यर्ब्रह्मेन्द्राय वज्रिणे अकारि अविष्टम् धिरो धृतम्बुरम् धीर्यदस्तमन्योभ्रामराणि बृहस्पते युवमिन्द्रस्तवस्वो दिव्यस्येषाथे पार्थिवस्य धत्तम् रयम् सुभदे गीरये चिद्यूजम् पात स्वस्ति भिस्वदानः अध्वर्यवरुणम् दुग्धवंशम् विभोदनमृढवायक्षिदीनाम् गौराद्वेदीयापानमिन्द्रो विश्वायेत्यादिसुतरोमिचरन् यद्दिवेदिवारुणम् दिवे दिवे भीतिविदस्य वक्षि ृथिवाहिमानमुवाच येन्द्रवप्रादोर्वान्तरिक्षम् युधा देवेभ्यो वरीवत्सजवत्स योधया महतो मन्यमानान् साक्षामरान् बाहुभिश्वासदानान् गर्वानृहृत इन्द्राभिरुद्ध्यास्तम् त्वयादिम् सौस्रभसञ्जयेव प्रेन्द्रस्य मोदम् रहमानामघवायाचकार ेदम् विश्वस्य गवामधिकोपतिरेकायन्द्रभक्षीमहीते प्रजातस्य स्वाहा ृहस्पदेवमिन्द्रस्वो दिव्यस्येषाथे प्रतपार्थिवस्य धत्रम् गृहम् सुभदे गीरये ऋज्यूयम् पात स्वस्तिभिस्वदानः परो मात्राया तन्वा वृथा नगरे महित्वमन्वश्नुवन्ति ृथिव्या विष्णो देवत्वम् परमस्य वित्से हरे विष्णो जायमानो न जातो देवमहिम्नः परमन्त्रमाप उदस्तभ्राणाच वृक्षम् त्रिभन्तम् दादर्थप्रालीम् प्रमुखम् पृथिव्याः इरावतीधेनुमदीः भूतम् सूयवसिनी मनुषेण सस्याभ्रामोरजीविष्णवेदे दत्तपृथिवीमभितो मयूखैः पुरम् यज्ञाय चक्रधुर्लोकम् जनयम् प्रासूर्यमुदासमग्निम् दासस्य जिद्विडधिप्रस्य मायाजग्रहर्नरामृथनाद्येषु इन्द्राविष्णो ब्रह्मितास्तम्बरसरणपुरोरवतिम् च स्वचित्तम् शरणम् भरतिरसहस्रम् च शरणम् भरतो प्रत्यसूरचीयान् इयम् वीडाभिहति दृगन्तोरुक्रमादवसा वर्धयन्ति रे वा सोमम् विदधेषु विष्णोबिम्बदमिषो गजनेष्विन्द्र भगद्दे विष्णुवासाग्रेणो वितन्मे जुडस्तसिविष्टहव्यम् वर्धन् दत्त्वा दुष्टुतयो गिरो मे यूयम् पादस्वस्तिभिस्तदानः
ಜಾವೋ ಮತಿಂದ್ರಾ ಚಕ್ರಮೇ ಪೃಥಿವೀ ಮೇಘೇತಾ ಕ್ಷೇತ್ರೇದ್ರುವಾಹೋ ಅಸ್ತೀರೋಜನಾ ಸುರಕ್ಷಿತಿ ಸೃಜನೀ ಮಾಚಕಾರ ಪ್ರದತ್ತೇ ಅಜ್ಜಸೀ ಪ್ರವಿಷ್ಟಿ ಭಜನಾರಿ ವಿದ್ವಾನ್ ತವ ಸಮತಲೇ ವಿಷ್ಣಾಪರಿಚಕ್ಷಣ ಭೋತ್ವಯದ್ವಕ್ಷೇಷ್ಟೋ ಅಸ್ಮಿ ಮಾನಪೋ ಅಸ್ಮದೂಭೇತನ್ಯೋಪೇ ಬಭೂತ ಪಠತ್ತೆ ವಿಷ್ಣಭಾಸಾಗ್ರೇಣೋ ಮಿತನ್ಮೇ ಬೃಹಸ್ಪತಿ ವಿಷ್ಟಹವ್ಯಂ ಅರ್ಧಂ ದತ್ವಾದೃಷ್ಟಿರೋ ಗಿರೋ ಮೇ ಯೂಜಂ ಪಾದಸ್ವಸ್ತಿಭಿಸ್ತದಾನಃ ಭದ್ರನ್ನೋ ಅಪಿ ವಾತಯಮನಃ ಓಂ ಹರಿ ಓಂ ಪ್ರಭ್ಯೋತಿರಗ್ರಾಜೇತೃಮೋಧೀಲಾ ಸದ್ಯೋ ಜಾತೋರೋದೀತಿ ಯೋಬ್ರಮೋಧೀನಾ ಅಪಾಂಜೋ ವಿಶ್ವ ಜಗತೋ ದೇವೀಶೇ ಸತ್ರಿಧಾತುಚರಣಂ ಸರ್ಣಾಯಂ ಸತ್ರಿವತ್ರಜ್ಯೋತಿಸ್ವಭಿಷ್ಟಾ ಅಸ್ಮೇ ಶರೀರೋದ್ಭವತಿ ಸೂತ ಉದ್ಭಜ್ಯತಾ ವಸಂ ತನ್ವಂ ಚಕ್ರಜೇಡಃ ತ್ರಿಲೋಃ ಪದಃ ಪ್ರತಿಗೃಹ್ಣಾದಿ ಮಾತಾ ತೇನ ಪಿತಾ ಬದ್ಧತೆ ತೇನ ಪುತ್ರಃ ಯಸ್ಮಿನ್ ವಿಶ್ವಾನಿ ಭುವನಾನಿ ತಸ್ತಸ್ತಿಸ್ರೋದ್ಯಾವಸ್ತ್ರೇಧಾ ಸತ್ರುರಾಪಾಹ ತ್ರಯಕೋಶಾ ಸಗುಪಸೇ ಚ ನಾಸೋ ಮಧ್ವಸ್ತೋದಂ ಚ ಪಿತೋ ವಿರತ್ಸಂ ಇದಂ ವದಃ ಪರ್ಜನ್ಯಾ ಯಸ್ವರಾಜೇ ಹೃದೋ ಅಸ್ವಂದರನಂ ಸಜ್ಜೋಜೋರ್ಷತ್ ಮಯೋಭುವೇಷ್ಟೇಪರಾವೋರೀರ್ದೇವೋಪಾಸ್ವೀನಾತ್ಮ ಜಗದಸ್ತಸ್ತುಸ್ಥಾನ ಅರ್ಜನ್ಯಾಯ ಪ್ರಾಯ ಪುತ್ರಾಯ ಮೀಹುರೇ ಸದೋಯವ ಸಮಿಚ್ಛತು ಯೋಗರ್ಭಮೋಗಧೀನಾಂ ಯುವಾಂ ಕೃಣೋತ್ಯರ್ವತಾಂ ಅರ್ಜನ್ಯಃ ಪುರುಷೀಣಾಂ ತಸ್ಮಾಯಿ ಆಸ್ಯೇ ಹರ್ಜೋತಾ ಮಧುಮತ್ತಮಂ ಇರಾನ್ನ ಸಂಯತಂ ಗಳಗ ಸಂವತ್ಸರಂ ದಾನಾ ಬ್ರಾಹ್ಮಣಾ ಪ್ರದಕಾರಿಣಾ ವಾಚಂ ಪರ್ಜನ್ಯ ನಿಂದಿತಾ ಪ್ರಮಂಡೂಕಾ ಅವಾರಿಭೋ ದಿವ್ಯಾ ಆಪೋ ಅಭಿಯದೇ ರಮಾಯಂ ಧೃತಿಂ ನ ಶುಷ್ಕಂ ಸರಸೀಲಗಾನಂ ಗವಾಮಘನಮಾಯುರ್ವತ್ಸಿನೀನಾಂ ಮಂಡೂಕಾನಾಂ ಭಗ್ನುರತ್ರಾರ್ಮೇದಿ ಯದೀಮೇನಾಂಗುಸತೋ ಅಭ್ಯವರ್ಷೇತ್ರಶ್ಯಾವದ ಪ್ರಾವೃಷ್ಯಾಗತಾಯಾಂ ಅಖರೀಕೃತ್ಯಾ ವಿತರನ್ನ ಪುತ್ರೋ ಅನ್ಯೋ ಅನನ್ಯಮುಭವದಂತಮೇದಿ
अन्यमनुगृह्णात्येनो दवां प्रसर्गेण मन्त्रिघाताम् मन्दो को यदभिवृष्टः कनिष्ठम् विष्णुस्तम् वृङ्गे हरीते नवाजम् यदेणामन्यो अन्यस्य वाजम् साक्तस्येव वदति शिक्षमाणः सर्वम् तदेषाम् समृधे भवर्भयत्सु वाजो वदधराध्यत्सु गोमायुरेको अजमायुरेकः कृष्णेको हरितरेकरेणाम् समानम् नामविभ्रतो विरूपाः पुरुद्रावाचम् दिवि सर्वदन्तः ब्राह्मणादो अरिहात्रेण तो वेदरो न पूर्णमभितोपदन्तः संवत्सरस्य ततः परिष्टयन्मण्डूकाः प्रावृषीणम् बभूव ब्राह्मणादस्वामिनोवाचमक्रतब्रह्मगण्वन्तः परिवत्सरीरम् अध्वर्यवो घर्मिणः सृष्टिदानाविर्भवन्दिगुह्यानकेचित् देवगीतिम् जुगपद्वादरस्य ऋतुम् नरो न प्रमीणम् चेते संवत्सरे प्रावृष्ट्यागतायाम् तप्त घर्मास्नुवदे विसर्गम् गोमायुरदायमायुरदात्मस्मीरदाध्वरितोपसूनि गवाम् मण्डूकादलदस्युदानीसहस्रसारे प्रतीरन्तायुः उपप्लवदमण्डूकी वर्षमावदधादुरि मध्ये हृदस्य प्लवस्य गृह्य चतुरः परः इन्द्रारो मातपदम् रक्षरुब्जरम्यत्वयदम् मृगनातमो वृथाः परावृणीतमधिकोऽन्योगतम् फलम् नृदेथाम् निशीतमत्रिणाः इन्द्रारो मासमघम् समभ्या अघम् तपुर्ययस्तु सर्वग्निवाङ्गीव कर्जादे घोरचक्षसे द्वेणोधत्तमनवायम् की वीरिणे इन्द्रादोपादुष्कृतो भव्ये अन्तरनारणम् भवे तमसि प्रविध्यतम् यथानाथः पुनरेकस्तनोदयत्तद्वामस्तुरहसेवन्युमच्छवाः इन्द्रारोमावत्तजातम् दिवो बलम् संपृथिव्याघतम् सायतर्हणम् उत्तक्षतम् स्वर्या अम्बर्वरे ज्योतिरक्षो वावृधानम् निजूर्वधः इन्द्रारोमावत्तजातम् दिवस्पर्जग्निदप्तेभिर्जुवमस्महन्नभिः कपुर्वधेभिरजनेभिरत्रिणो निपर्षाने विद्यतम् जन्तो निःस्वभनम् इन्द्रासो मापरीवा भूतु विश्वत इयम् मतिः कक्ष्यास्वेव वाजिना याम् वाम् होत्राम् परिहिनोमि मेधदेवा ब्रह्माणि नृपदीव जिन्वतम् प्रतिस्मरेधाम् कृतयद्भिरेवैर्हरम् ध्रुवो रक्षसोभङ्गुरावतः इन्द्रासोमादुर्कृदेवा सुखम् भोज्यो नः कदाचिदभिलासदिद्रुहा यो मापाके नमनसागरम् तमभिचष्टे अनृतेभिर्वचोभिः पापयिवकाशिना सङ्गृभिरासनम् नश्वासदयन्द्रभक्ता ये पाकसंसम् विकरम् तये भैर्ये वा भद्रम् दूढयन्ति स्वदाभिः अराजे पातान् प्रदातु महावा दधातु निर्वृतेरुपस्थे यो दोनसंवित्सति अग्नेयो अश्वानाम् योगवाम् यस्तनूनाम् ऋपुस्तेनस्ते जगद्दभ्रमे दुर्निबलीयताम् तन्वा आतनाच
సరస్వస్ ఆదనాదిశ్రీధివీరో అస్ విశ్వా సోమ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 ో
प्रसीदौ सजाते यदि वागमृतते वासमुखम् वा देवाप्योगे अग्ने किमस्मभ्यम् जातवेदो हृदेद्रोघवाचस्ते निर्वृतसंसन्ता अद्याहूरीय यदि जातदारो अस्ति यदि वाचस्तदपूरूढस्य अथा सवीरैर्दशभिर्वियूजायो मामोघम् जातु धानेत्याह यो मायाधम् जातु धानेत्याह यो वा रक्षा शुचिरस्मीत्याह इन्द्रस्तम्भम् त्वमहतापदेन विश्वस्य जन्तो रधमस्पदीष्ट प्रजाधिकादिखनकले वनक्रमपद्रुवा तन्वा अङ्गुहमाना पौराङ्कनन्तानपदपदीष्टग्रावानोघ्नन्तु रक्षत उपब्दैः युधिष्ठध्वम् मरुतो भिक्ष्वी इच्छत गृभागत रक्षतस्तम्बी रक्षण पयो ये भूत्वी पतयम् विनर्त्यभिर्जे बालिपो दधिरे देवे अध्वरे प्रवर्तय दिवो अस्मानमिन्द्रतोमासितम् मघवान् संश्रीस्वाधि ग्रादवाक्तादधरादुदग्रादभिजरक्षतपर्वतेन एतभुत्ये पादयम् विश्वयादभगिन्द्रम् दित्सम् दिधित्सवोदाभ्यम् शिशीते चक्रः पिशूनेभ्य पदम् नूनम् सृजदशनिम् जातुमध्याः इन्द्रो जातु नाम भरतरासरोहर्मसीनामभ्याविवासताम् अभीतु चक्रः प्रदुर्यथा पदम् पात्रे अभिन्दान् सदलेति रक्षसाः कुलोकजातम् सुश्लोकजातम् जगिष्वजातमुदलोकजातम् सुपर्णजातमुदगृध्यजातम् ऋषदे वक्रमेण रक्ष इन्द मानो रक्षो अभिनज्यातुमावदामोचरुजातीनीतिनाः पार्थिवात्मात्मम् सौन्दरिक्षम् दिव्यात्मात्मस्मान् इन्द्रजहि माम् संजातुधानमुदश्रियम् मायदासासदानाम् विग्रीवासो मूलदेवानृतम् तु मादेशान् सूर्यमुच्चरन्तम् प्रतिचक्षविचक्षवेन्द्रश्च सोमजागृतम् रक्षोऽभ्योपधमश्च तमसनिम् जातु मध्याः विश्वेश्वराय नमः ॐ माचीरण्यद्विषम् सदसहायो मारीरण्यत इन्द्रमिश्रो दारुणम् सदा सुदेवोरुक्षाच संसद अभद्रकिरणम् मृगमयथाजुरम् कान्न दर्षभीसमम् विद्वेषणम् संवनानो भयङ्करम् मम्भिष्टमुपजादिनम् यच्चिद्धित्वा जनादिवेनाभवन्तभूतये अस्माकम् ब्रह्मेतमिन्द्रभूतदेहाविश्वा च वर्धनम् विदर्तोर्यन्ते मघवन् विभस्योर्जो विभोजनानाम् उपक्रमस्व पुरुषोपमाभरवादनम् मे दृष्टमूले
महेशरत्वामद्रिपरा शुल्काय देनाम् ्राजनायुताजवज्रिगोरसराजसरामघ्याङ्गिन्द्रादिमे विदुरभ्रादुरभुञ्जः माता च मे सदयसमावरोदसत्वनाजनाधे कुबे यथ क्वेदसि पुरुत्रा सिद्धिते मनाः अलर्षयुद्मखजगत्पुरन्दरप्रगायत्रागासिकुः प्रास्मैकायत्रवत्तरभावा दुर्जः पुरन्दरः याभिः काण्वस्योपभरिरासनम् जासद्वज्रीयत्पुराः ते ते सन्दीरसग्विनश्वदिनोदेतहस्रिणाः अश्वासोजे ते वृषणोरभद्रभस्ते हृन्नस्तोजमागहि आत्मा अद्यतमद्दुःखाम्भुवेगा यत्र वेपदनम् इन्द्रम् धेनम् सुदुःखामन्यामिडमुरुधा रामरम् कृतम् यत्तुरत्सूरजेत सम्भङ्को वातश्च बन्दिना वहकुत्समाब्जुनेयम् सरक्रोत्सरद्गणधर्मलमसृतम् यदितेजीतविसृष पुरा जत्रभ्य आदृराः सन्धादासन्धिमघापुरोपसृष्कर्ताभिकृतम् पुनः मा भो मरिष्यायेन्द्रत्वदरणायिव प्रजिलान्यद्रिवो दुरोडासो अमन्महि अमन्महीलनासवो लुग्दासश्चरत्रहन् सकृत्सुरे महतादूरराधतादस्त्वमन्मुदीमहि यदि स्वामहमश्रवदस्माकमेन्द्रविन्दवः शिरः पवित्रम् सुसृवान् स आसवो बन्धम् दुरुग्र्यावृधाः किम् भावादुःसख्युरागहि उपस्तु धर्मघो नाम् मृत्वा भत्वहादेवश्विरुणिम् सोताहिवमद्रिभिरे मे नमसुभावत गव्यावस्त्रेव भासयन् दयेन्द्रो निर्दोक्षरन् भक्षणाभ्यः अधत्मो अधैवाजिवो बृहतो रोचनादधि अजाबद्धस्वतन्द्रा गिरा मम जाता सुक्रतो गृणा इन्द्राय सुमलिन्दमम् सोमम् सोतावरेण्यम् शक्रयेणम् दीपयद्विश्वया धियाम् बाणम् अवाजयम् त्मा सोमस्य गल्दया सदायाचनन्महम् गिरा भूर्यम् मृगम् न समानेषु चक्रुधाङ्गीरानन्दयाजिवत्ग्रमुग्रेण समसा विश्वेषाम् सुदानम् मदच्युतम् मदेः सेवा देवार्या गुरुदेवो मत्ताय दासुषे सदम् वदेतस्तु वदे च रासते विश्वगौर्तोरिषुरः येन्द्रजाहिमत्स यत्रेण देवराधसा सरो न प्राश्युतरम् सभीतिभिरासो मेभिरुस्थिरम् आत्मा सहस्रमासतम् युक्तारथे हिरण्ये ब्रह्मयुजो हरय इन्द्रकेशिरोपहम् सोमवीरये आत्मारथे हिरण्यजे हरिमयूरसेव्या श्रीपृष्ठावहताम् मध्वो अन्धसो विवक्षणस्य पीतले अस्य गर्वणस्तुतस्य पूर्ववायीव परिष्कृतस्य नदीनयमासुतिष्ठारुर्मदाय वर्त्यते जये को अस्ति दंसना महाम् उग्र अभिव्रतैः गमत्सीप्रीनजोषरागबद्धबन्धपरिवर्जति
स्वंवरम् चरुष्मवम् बृहदेष्टस्य संवेणक त्वमम् भानुचरोऽधद्विदायिनीम् द्रहव्यो भुवाः मम त्वादूरमुदीरे मम मध्यन्दीरे दिवः मम प्रवित्वे अपि सर्वरेव समास्तोमासो अवृत्सदा देवम् दृष्टासो मघोनाम् इन्दिराः प्रपति परमज्ञागस्य मेध्यादिते आजलस्वान्वरम् वदस्वभजाहम् रथे रुगम् उत वामस्य वसूनश्चिकेतधियोऽस्ति याद्वः पशुः निद्रामह्यम् मामहेश्वरत्वजाहिरञ्जया येन विश्वान्यभ्यस्तु सौभागासङ्गस्य स्वनद्रथः अधर्वायो गिरतीदासभन्यानाङ्गो अग्ने दशभिस्वहस्रैः अधोक्षमोदसमग्रम् पुरुषम् नो नलाजीवसरसो निरतिष्ठन् अन्वस्य स्थूरम् ददृते पुरस्तादरस्त ऊर्ववरम्भमाणः सस्वजीनार्यभिचक्षाघसुभद्रमर्यभोजनम् बिभर्षि इदम् वासो सुदान्धापि बाहवोर्नमुदरम् अनाभयम् रिमादे ऋभिर्भूतः सुतो अस्मैरव्यो बालैः परीभूतः अस्तो न निक्तो नदीषु तम् देयवम् यथा गोभिः स्वादुम कर्म श्रीणन्ताः इन्द्रत्वास्मिन् सरमादे इन्द्रयित्सोमवाजे क इन्द्रस्तुतवा विश्वायुः अन्तर्देवान्मत्यांश्च न यम् शुक्रो न दुराशीर्न चक्राभूरुव्यजसम् अवस्मिन् वरे सुभार्दम् गोभिर्यदी मन्ये अस्मिन् मृगन्नव्रामृगयन्ते अभिच्छरम् दिधेभिः त्रयैन्द्रस्य सोमासुदासस्वम् देवस्य स्वेक्षरे सुरपाम्नाः त्रयःकोसासश्चोरन्दिश्रश्चम् वा अश्वपूर्णाः समाने अधिभार्मन्ने श्रुतिरधिगुरुनिष्ठाः क्षीरैर्मध्यदासीर्तः दध्नामन्दिष्ठः सूरस्य जिमेत इन्द्रसोमास्तीव्रासः शुक्रा आशिरम् जाचन्ते ताम् आशिरम् पुरोरासमिन्द्रेवम् सोमम् श्रीणिः रेवन्तम् भित्त्वा शृणोमि हृत्सुपीतासो युध्यन्ते दुर्मदासो नसुरायाम् ूधर्मनग्नाचरन्ते देवान्निद्रेवतस्तोता स्यात्पावतो मघोनाः रेदुहरिव श्रुतस्य उत्थम् जनसचलाः नमगो रविराजीकेत नकायत्रम् गीयमानम् मान इन्द्रपि यत्नदेवादर्धदेवरादाः शिक्षासीरस्वजीभिजवत्पादिरर्थायिन्द्रत्वायम् दस्वरायः अन्वा उक्तेभिर्जरन्ते नघे मन्यतापवनवज्रिन्नवसो नविष्टौ न वेदस्तोमम् जिगेत इच्छन्ति देवा सुन्वन्तम् न स्वप्नाय स्पृहयन्ति यन्ति प्रमादमदन्द्राः वोढप्रजा हिमाजेभिर्माहृणीथ अभ्या अस्मान् महान् इव युवजानिः मोष्वा अर्जदुर्घणा वान् सायङ्करदारे अस्मत् श्रीरजीवजामादा विद्माह्यस्य वीरस्य भूरिजावरीम् सुमतिम् ऋदातस्य मनांसि आदोढिम् जगन्वामन्दम् नखा विद्वदवसानात्
यदस्तरम् सदनम् भूते ज्येष्ठेन्द्रायोमम् धीराय शक्राय भराभिबन्धर्याय यो वेदिष्ठोऽव्यतिष्वस्वावन्तम् जतिर्भ्याः वाजम् सोदृभ्यो गोमन्दम् अन्यम् पञ्चमित्सोदाराधावधमद्याय सोमम् वीराय सूराय पादावृत्रः सुरमागागमनाले अस्मत् नियमते सुतमूर्धिः एहरये ब्रह्मञ्जाधग्मावक्षतस्सखायम् येभ्यः श्रुतम् निर्वाणसम् स्वादभस्तो मायाहि सीतास्तो मायाहि श्रिप्रेन्द्रुषे वस्तुतिः वो नायमच्छासधमादम् सुतस्तया स्वावर्धम् जिमहे राधसे गृह्णाय इन्द्रकारिणम् मृधन्ताः इदस्तयास्ते गिर्वाहमुक्तानि तत्र दधिरेशवासि ये वेदेर्वाजाङ्गे गोवद्रहस्तः सनादवृत्तोदयते हन्तारम् दक्षिणेन्द्रः पुरोपूर्वभूतः महान् महीभिस्वजीभिः यस्मिन् निःश्वासर्षणय उदच्छोत्नाद्र्यांसि अनुभेन्मन्दीमघोराः येन एतानि चकारेन्द्रो विश्वायोति शृण्वे वाददा वा मघोराम् प्रभर्तारथम् गव्यन्तमपाराच्छिद्यमवाजि ीनोमसुतलिगोढाः समीता विप्रो अर्वद्भिर्हन्ता वृत्रम् गृभिः सूराः सत्यो पिता विहन्तम् यजद्वैरम् प्रियवेधा इन्द्रम् सत्रा चामनसा यो भूत्सोमैः सत्यमद्वा राधस्रावसं सत्पादिम् स्रवस्कामम् गुरुत्मानम् कण्वासो गातवादिनम् यदृते दिग्गास्वदेभ्यो दात्सकाग्रभ्यस्तीवान् ये अस्मिन्तामस्त्रीयम् इच्छाधीवन्तमद्रिवकान्वम् मेऽभ्यादिधिम् मेषो भूतोऽभियन्नराः शिक्षा विभिन्नो अस्मै सत्त्वादिभिपाददत् अष्टापरसहस्रा उदरुत्ये पयोर्धा मातीर्णश्चाय वामहे पिपासुतस्य दशि मामत्सानयन्द्रगोमतः आविर्नो बोधितसमाद्यो वृधे स्माबन्धु ते धियाः भूयामाते सुमतौ वाजिनो वचनम् मानस्तरभिमाले अस्मान् चित्राभिरवदादृष्टिभिरानः सुम्ने श्रूयाम इमावत्त्वा पुरूपसो गिरो वर्धम् दुयामम पावकमन्नाश्रितयोभिपतियोभिस्तोमीरमुदः अयम् सहस्रमृषेभिः सहस्कृतसमुद्रजीवप्रदे सद्यस्यो अस्य महिमाग्रेणेतवो जिज्ञेनो विप्रराज्ये इन्द्रविद्देवतादय इन्द्रम् प्रयत्यध्वरे इन्द्रम् समीके वरिणो भवामः इन्द्रम् धनस्य साधये इन्द्रो ब्रह्मारोदीपप्रथक्षवरिन्द्रसूर्यमरोचयत् इन्द्रेन्द्रे सुभारासीन्द्रवः अभित्वा पूर्वपीतजयिन्द्रस्तोमेभिराजवः सर्वस्वरम् रुद्राग्रन्दपूर्णयम् अस्येदिन्द्रो वावृधे वृष्ट्यम् सभोमदे सुतस्य विष्टानि
अर्जादमस्य महिमानमाजवो नष्टुवन्ति पूर्वथा तत्त्वायामि सुवीर्यम् तद्ब्रह्म पूर्वजित्वे येनादिभ्यो गृहभेदनेन हितेन प्रस्करन् भवामीह येया समुद्रमसृजो बहिरसदयिन्द्रवृष्टिः सद्यस्योमिचक्रे सद्धीनरिन्द्रयत्वारिन्द्रामे सुवीर्यम् सद्धिमालाय प्रथमम् विरासते सद्धि स्तोमाय पूर्व्य सद्धीनो अस्य पौरमापि सधियन्द्रजासरः सद्धियतामृतमम् श्रावकम् कृपमिन्द्रप्रापस्वर्णरम् कर्णव्यो अदशीनाम् पुरोग्रेणीतमत्याः महेन्द्रस्य महिमानमिन्द्रियाम् स्वगृहन्त आनसुः कतुस्तु मन्दारितयन्द्र देवतर्षिः को विप्राहोहते कदाहवम् अघवन्निन्द्रजन्वदः कतुस्तु वद आगमः ृत्ये मधुमत्तमागिरस्तो मासैरते अत्रादितो धनसाक्षीतो वाजयम् दोरथायिव हनुन्वायिव भृगवसूजायिव विश्वविद्धितमानुः इन्द्रम् स्तोमे ब्रह्मयम् त आजवः प्रियमेधासो अस्वरन् युक्ष्वाहिरन्तमहरीन्द्रपरावताः अर्वाचीनामघवान् सोमवीतय उग्रविश्वेभिरागहि इमे हि कारवो वावसद्धिया विप्रा सोमेधराजये सर्वम् नोमघवन्निन्द्रगर्वणो वेणो न श्रीमधीरवम् ीर्भ्यो वृत्रम् धनुभ्यः स्फुरः निरद्भूतस्य मृगयस्य मालिनो यः पर्वतस्य कालः निरग्नयोर्विधर्निरुजो निःसोम इन्द्रियो रसाः निरन्तरिक्षादधमो महामहिम् गृहेदलिन्द्रवंश्यम् मेरुन्द्रो मरुतः पाकस्थामागौरयानः विश्वेरात्मनादोऽभिष्टमुपेव द्विविधावमानम् रोहितम् मे पाकस्थामासुरम् रक्षप्राम् अदाद्रायो विबोधनम् यस्मा अन्येतसप्रतिदुरम् वहन्ति वह्नयः असंवयो न दुग्ध्यम् आत्मा विदुस्तरोर्वाजोदाध्यञ्जनम् तुरीयविद्रोहीतस्य पाकस्थावानम् भोजम् दातारमब्रवम् यजनम् नाकारवाहुधन्याग्बाहूयसे नृभिः सीमा पुरोषोतो अस्यानवेशि प्रसर्धदुर्वसे यद्वारुमेरुष मे शवके कृपयिन्द्रमादयशेषा अन्वासस्वा ब्रह्मभिस्तोमवाहसयिन्द्रायच्छम् जागहि यथा गौरो अपागृहम् नृष्यन्नेत्यवेरीणम् आवित्रेण प्रवित्रेरुजमागहि कन्वेषु सदापिव मन्दम् दत्तामघवन्निन्द्रेन्द्रोराधोयायरुन्वदे आमुक्षासोमामुरिवश्चमोसुतम् ज्येष्ठम् दत्तनिषेधः प्रचक्रे सहसा सहो भवञ्जमन्युमोजसा विश्वेत इन्द्रमृतनादमो यहो निभृक्षायीवये मिरे सहस्रेणेव सरदेवीयुधाय सहानलुपस्तुतिम् उत्तमकारकम् कृते स्वीर्ये दास्मो दिनमुक्तिः मा भे ममाश्रामिष्मोऽग्रस्य रक्षेद महत्ते विष्णोऽभिरक्षम् कृतम् रस्येम दुर्लसंयुतम्
सर्वजामनस्मिज्ञम् वावसे विधानदानो अस्य रोषति मध्वारमृतकासारेण धेन वस्तुजमेन्द्रवाजः अश्वीरूपयुज्यो माम् गिरिम् रथे सदाः स्वात्रवाजादिसभामुप निमेघमानो मघवन् दिवे दिवो जिवेशः द्रावयात्वम् सोममिन्द्रः पिपासति उप नूनम् युजिदेर्षणाहरी आच जगामवृत्रः स्वयम् दित्समन्यते दासूरिर्जनो यत्रा सोमस्य दृम्पसि इदम् ते अह्नम् युज्यम् समुक्षितम् तस्येहि प्रद्रवापिव अथेष्टायाध्वर्यवसोममिन्द्रायसोतन अधिप्रद्रस्याद्रजोऽपिचष्टते सुन्वन्तो दास्वध्वरम् उपपद्रम् आपातावृषणाहरी इन्द्रमपसु वक्षतः अर्वाञ्चम् त्वासत्ययोध्वरसृजो वहन् सुसवने तुप भूषणम् वृणीमहे युज्याय पुरुवसम् सक्रशिक्षपुरुहूतलो धियादुजे राजोऽपिमोचन सन्नस्तुसि भुरुजोरिवक्षुदम् रास्व राजोऽपिमोचन वेदन्नस्तु वेदमुस्त्रियम् वसुयन्तम् हिनोषिमत्यम् देवि त्वा पूर्णम् रञ्जसेवे विस्तोदवाघृणे तदस्य वेम्यरणम् हि तद्वसोऽस्तुषे वज्रायसाम्ने परागाभोजवसङ्गच्छिदाग्रणे नित्यम् रेक्नो अमर्त्य अस्माकम् पूषन्नदिता शिवो भवम् पृष्ठो वाच साधये स्थूरम् राधस्वदास्वम् कुरुङ्गस्य किमिष्टिषु याज्ञस्त्वेकस्य सुभगस्य रातिषु दुर्वसेष्वमन्महि दीभिः सादानि काण्डस्य वाजिनः प्रियमेधैरभिजूभिः षष्टिम् सहस्रानि निर्मजामजे निर्जोथानि गवामृषीः वृक्षाश्चिन्मे अभिभित्रे आरारणुः गाम् भजन्तमेहनाश्वम् भजन्तमेहनाः भद्रम् नो अपि वातयमनाः ओ हरिः ओ दूरादिहे भजत्सत्यगत विभानम् विश्वधारनत् नृबद्धस्रामनोजुजारसेन पृथुपाजसा स चेदे अश्विनोषसम् युवाभ्याम् वाजिनीवसुप्रदस्तो वा अनुक्षत वाचम् दूतो यथो विषे पुरुप्रजानभूतये पुरुमन्द्रापुरूपसु सुषे कन्वासो अश्विना संविष्ठावाजसा तमेषयम् तासुभस्वती गन्ता राधासुषो गृहम् तासु देवाजदासुषे सुमेधामवीतारिणी हृदयैर्गव्योजमक्षतम् आनस्तो ममुपद्रवतूयम् सेनभिरासुभिः जातमश्वेभिरश्विना येभिस्तिस्रः परावतो दिवो विश्वाः निरोचना ीजसा उत लोकोमजीजगुत सादीरगर्विदा विपथः सातयेशितम् आनोगोमन्दवशिरम् सुरथम् रयिम् गोढमस्वावदीर्षाः वावृधानासुभस्वजीजसा हिरण्यवर्तनी
पिपरम् सोम्यम् मधु अस्मभ्यम् वाजिने वसु मघवद्भश्च सप्रथा छर्दिर्यम् दमदाभ्यम् निरब्रह्मजनानाम् जाविष्टम् तु यमागतम् ओष्वा अन्याम् उपारतम् अस्य पीपदमश्विना युगम् मदस्य दारुणः मध्वो राधस्य धिक्ष्या अस्मे आवयतम् विजयम् सतलन्तम् सहस्रम् वृक्षम् विश्वधारितम् पुरुत्रादिजिवाम् नरा विश्वयम् देवनेशिनाः पागद्भिरश्विनागतम् जनासो वृत्तवर्यो हविष्वन्तो अरम् कृताः युवाभ्रावन्ते अश्विना अस्माकमद्यवामयम् सोमो बाहिष्ठो अन्तमः युवाभ्याम् भूत्वश्विना योहवाम् मधुनो धृतिराहितो रथदर्शने तदप्यपदमश्विना तेन नो वाजिनीर्वसूपश्वेतोकाय सङ्गवेः वहतम् पीवरीरिषाः ुत सिन्धोऽङ्ग्रहर्विदा अपद्वारेव वर्षतः अथवाम् भोग्यो विधत्समुद्रे जहितो नरा यद्वाम् रथो विभिष्मदाद् युवमृण्वाजना सत्यावीरिप्ताय हर्ण्ये सस्वदूतीर्दशस्यतः भिरायादमोतिभिर्नव्यासीभिः सुस्वस्तिभिः यद्वामृषण्वसूभे यथाकण्वमागतम् मृजमेधमुपस्तुतम् अत्रिम् सिञ्चारमश्विना यशोदगृत्वेदनेयम् शृङ्गोष्वगस्त्यम् यथा वादेषु शोभरिम् एतावद्वा मृगण्वसूवतो बाभूयो अश्विना कृणन्तः सुम्नमीमहे रथम् हिरण्यबन्धुरम् हिरण्याभीसुमश्विना आहिस्थातो दिविस्पृशम् हिरण्यजीवाम्रभिरीषा अक्षो हिरण्यजाः उभाचक्रा हिरण्यजाः तेन नो वाजिनी वसूपरापतश्चिदागतम् उभेवाम् सुष्ठुतिम् मम आवहेशे परागात् पूर्वीरसन्दावश्विना विशोदासीरमत्या आनो अर्जुम्नैरास्रवोऽभिराजादमश्विना उदरश्चन्द्राणा सत्या ेणवाहन्तु पर्णिनाः अच्छा स्वध्वनजनम् रथम् भावनुगायसम् वर्तते सः न चक्रमभिवाधते हिरण्ययेन ध्रवत्पाणिभिरश्वैः जीवनाना सत्या युवम् मृगम् जाग्रलाम् संसरोणन्वधु तानः कृङ्गविटादयम् तामे अश्विनादीनाम् नवानाम् युधादिचैत्यकृतशतमुष्ट्राणाम् ददत्सहस्रादशगुणाम् यो मे हिरण्यसन्द्रशोदशराज्ञोऽमम् भरत स्वरदायच्छैद्यस्य कृष्णयश्चर्मम् न अभियोजनाः माजीरेणापथागाद्येनेमेयन्ति चेतजाः अन्यो नेत्सूर्योहते भूरियावत्तरो जनाः महायन्द्रोजपूजसा पर्जन्यो वृष्टिमाीव सोमैर्वत्सस्य वावृधे मृतस्य विप्रतः प्रयद्भरम् दवह्नजः विप्रादस्य वाहसा कण्वायिन्द्रम् यदक्रतस्तोमैर्यज्ञस्य साधनम् यामिब्रूवरायूधम् समस्य मन्यवेऽपि सो विश्वानमन्दकृष्टजाः स
समुद्रादेवसिन्धवः ओजस्तदस्य त्रिषभुभेयत्समवर्तयत् इन्द्रश्चर्मे वरोदसी चिद्वृद्रस्य रोधतो वज्रेण सतपर्वणा शिरो विभेदवृष्णिनाः इमा अभिप्रणो नुमो विपामग्रेषु धीतजाः अग्ने शोचिर्नदिद्युताः गुहा सदीरुपद्मना प्रयच्छोचम् दधीतजाः कण्वार्धस्य धारया प्रतमिङ्गणसीमहिरयिम् गोमन्तमश्विनम् प्रब्रह्म पूर्वचित्तये अहमिद्धि विदुष्परी मेधामृतस्य जग्रभ अहम् सूर्ययिवाजनि अहम् रत्ने नमन्म नागिरस्वम्भामि कण्भवत् येनेन्द्रस्वष्पमिद्दधे हे त्वामिन्द्रणदुष्टुपुरुषयोजे च दुष्टुवः त्वमेद्वर्धस्व सुष्ठुतः यदस्य मन्युरध्वनेद्विरत्रम् पर्वसो रुजन् अपस्स मुद्रमैरायत् विदुष्णा इन्द्रधर्मसिंवज्रम् जघन्धरस्य वि ऋषाह्योग्रदृण्विषे नद्यावैन्द्रमोदसामान्तरिक्षाणि वज्रिणम् न विव्यजन्तभूमयः यस्त इन्द्रमहीरपस्त भूयमानमासयत् नितम् वज्रासुतिष्णतः य इमे रोदसी महीषमीसी समजग्रभीत् तमोभिरिन्द्रतम् गूहः इन्द्रजराजस्वाभृगभोजे च दृष्टुवः ममेदुग्रश्रुधीहवम् इमास्त इन्द्रविष्णयो भृतम् दूहत आशिरम् येनादस्य विद्युषीः या इन्द्रप्रस्वस्वासागर्भमचक्रिरन् परिधर्मे वसूर्यम् स्वामिच्छावदस्वदे कण्वा रुक्षेन वा वृधः स्वाम् सुदास इन्द्रवः सवेदिन्द्रप्रणीतिशूतप्रशस्तिरद्रिवः यज्ञो वीरम् दसाय्याः आन इन्द्रमहीमिषम् पुरन्नदर्शिको मतीम् उदा प्रजाम् सुवीर्यम् उदत्यता स्वश्रियम् यदिम् ्रनाहुषीष्वा अग्रे भिक्षुप्रदीदयत् अभिम्रजन्नदग्निषे सूरभुपाकचक्षसम् यदिन्द्रमृगजासिनः यदङ्गतविषीयसैन्द्रप्रराजशिक्षितीः महाङ्गभारभोजसा सम्वाहविष्णजीर्विषमुपब्रुवतभूतये पुरुद्रज समिन्दुभिः उपह्वरे गीरीणाम् सङ्गते च नदीनाम् विद्याविप्रो अजायत अथ समुद्रमुद्वतश्चिकित्वा अवापश्यति यतो विपानये जाति आदित्रत्रस्य रेतसो ज्योतिष्पश्यन् दिवासरम् परो यजिध्यते दिवा कण्वादीन्द्रदेवतिम् विश्वे वर्धम् दिपुंस्यम् उतोषविष्ठवृष्ण्यम् इमाम् मा इन्द्रदुष्टतिम् जुषस्व प्रसुमामव उत प्रवर्धयामतिम् उत ब्रह्मण्याभयम् तुभ्यम् प्रवृद्धवद्रिवः विप्रादक्ष्मजीवसे अभिकण्वा अनुषदापोनप्रवता यतीः इन्द्रम् वनन्वतीमतिः इन्द्रमुत्थामीवावृधः समुद्रमीव सिन्धवः अनुत्तमन्युमजरम् आनो याहि वरापतो हरिभ्याम् हर्यराभ्याम् इममिन्द्रसुतम् वीव स्वामिद्रहन्तभजनासो वृत्तपरिषः हवम् देवाच सादये अनुत्वा रोदसी भुवे वर्चेतसम्
अनुसुभानास इन्द्रवः मन्दस्वासुस्तन्नरभुतेन्द्रसर्जनावति मत्स्वाभिवस्वतो मती वावृधानमुपद्यविर्षा भज्यरोरवीत् वृत्रहासोमपातमः ऋषिर्भिपूर्वजा अस्य कैशाः नवोजसा इन्द्रजोष्पूयसेवसु अस्माकम् त्वासुतामुपवीतपृष्ठा अभिप्रजाः शतम् वरन्तु हरयः इमाम् सुपूर्याम् धियम् मधोऽर्घृतस्य विद्युषीम् कन्वा बुद्धेन वा मृदुः इन्द्रमिद्विमहीनाम् मेधे वृणीतमत्याः इन्द्रम् सनिष्वरूतये अर्वाञ्चन् त्वा पुरुष्टुरप्रियमेधस्तुता हरिः सोमपेयाय वक्षतः शरदमहन्दिरिन्दिरे सहस्रम् वर्षा वादते राधाम् श्रियाद्वानाम् तेने सतान्यर्वताम् सहस्रादशगुणाम् सदुष्पज्राजाम् मे उदानकगोदिमुष्ट्राम् च दुर्युजो दधत् सर्वसायाध्वम् जनम् श्रेष्ठभविरमरुतो विप्रो अक्षरत् त्रिपर्वतेषु राजथा यजङ्गतभिधीयभोजामम् शुभ्रावतिध्वम् निपर्वताहासत उदीरयन्त वायुभिर्वास्रासः कृष्णीमातरः युक्षन्त विद्युषीविषम् पवन्ति मरुतोमिहम् प्रवेपयन्ति पर्वतान् यद्यामयान्ति वायुभिः यद्यामायवो विकृन्ति सिन्धवोऽपि धर्मणे महे दुष्माजये निरे युष्मा उनक्तभूतये युष्माञ्जिवाहवामहे युष्मान्द्रयत्यध्वरे उद्धृत्ये अरुणप्सर्वश्चित्राजामेभिरीरते आस्राधिष्णुना जिवः सृजन्ति रश्मिमोज सापन्थाम् सूर्याय यातवे ते भानुभिर्वितस्थिरे इमाम् मे मरुतो गिरमिमम् सोममृभुक्षणः इमम् मे वनताहवम् श्रीनिसराम् श्रीकृष्णयोदुदुःख्रे वज्रिणे मधु उत्सङ्गवह्नमुद्रिणम् मरुतो यद्धवो दिवस्सुम् नायन्तो हवामहे आदूनमुपगन्तन यूयम् भिष्ठासूदानवो रुद्रारुभुक्षणोदमे उत प्रचेतसोपते आनो रयिम्मदच्युतम् पुरुक्षम् विश्वधायसम् यत्तामरुतो दिवः अधीवयद्गिरीणाम् यामम् शुभ्राजिध्वम् स्वानेर्मन्दध्वयिन्दूभिः एतावदस्तिलेषाम् सुम्नम् भिक्षेतमर्त्याः अदाभ्यस्यमन्माभिः ये द्रप्सा जीवरोदसीधमन्त्यनु वृष्टिभिः उत्सम् दुहन्तो अक्षीतम् उदुस्वानेभिरीरथमुद्रथैरुदु वायुभिः उत्सोमैः कृष्णीमातरः ये नामदुर्वसं यदुम् येन कण्वम् धनस्पृतम् काये सुतस्य धीमहि इमाभूवः सुदानवो घृतम् न विप्युषीरिषाः वर्धान् काण्डस्य मन्मभिः नूनम् सुदानवो मदसा वृत्तपरिहिडः ब्रह्मा गोवः सपर्यति महेश्वयध्यवः पुरा सोमेभिर्वृत्तपरिहिडः सर्धाङ्घृतस्य विन्वथ समुद्रे महतिरपस्सम् क्षोणीसमसूर्यम् सम्वज्रम् वर्मसो दधुः
शत्रम् पर्वसो जयुर्विपर्वताङ्गराजिनः चक्रानावृष्णिपौंस्यम् अनुत्रतस्य युध्यतः सुष्णामावन्नुतक्रतुम् अन्वेन्द्रम् वृत्रतूर्येः युज्यद्धस्त अभिद्यवशिप्रासीर्षङ्गीरण्ययीः सुभ्राव्यम् जतश्रिये उशनायत्वा रावत उक्ष्णोरन्ध्रमयातन यौर्णचक्रतद्भिया आनो मखस्य धावने स्वैर्हिरण्यपाणिभिः देवासमुपगन्तन येषाम् बृहदीरथेर्वहतिरोहीतः यान्ति शुभ्रारिणन्नपः सुषोमे सर्जनाभक्त्यार्जीके पश्चावधि ययुर्निचक्रजानराः कदागच्छाधवरुदयित्था विब्रह्मवामानम् मार्दीकेभिर्नाधमानम् अर्ध नूनम् कध प्रियो यदिन्द्रमजहातन को वः सखि त्वमोहदे सहोर्वो वज्रहस्तैकण्वासो अग्निम् मरुद्भिः सुषेहिरण्यवासीभिः ओषवृष्टप्रयज्जूनानम् व्यसे सुभिताय अवृत्याम् चित्रवाजान् गिरजश्चिन्निगीहते परिशानासो मन्यमानाः पर्वताश्चिन्नियेमिरे आक्षरावानो वहन्तन्तरिक्षेण पततः धातारस्तु पतेमयाः अग्निर्हिजानि पूर्यच्छन्दो न सूरो अर्चिषाः ते भानुभिर्वितश्चिरे आनो विश्वाभिरुदिभिरश्वीनागच्छतम् युवाम् यस्राहिरण्यवर्तनीपिवरम् सोम्यम् मधु आनूनम् जातमश्विनारथेन सूर्यत्वजा भुजीहिरण्यवेशसा कविगम्भीरचेतसा आयातम् नहोषस्पर्यान्तरिक्षात्सुभिक्तिभिः वाधो अश्विना मधुकण्वानाम् सवने सुतम् आनो यातम् निरस्पर्यान्तरिक्षादध प्रिया पुत्रः कण्वस्य वाभिः सुषाव सोम्यम् मधु आनो यातमुपश्रुत्यश्विना सोमबीदये स्वाहा सोमस्य वर्धना प्रकबीधीतिभिर्नरा यच्छिद्धिवाम् पुनर्षयो जुहुरेव सेनरा आयातमश्विनागतमुपेमाम् सुष्टुतिम् मम इवश्चिद्रोचनादध्यानो गन्तम् स्वर्विदा येभिर्वत्स प्रचेतसा स्तोमेभिर्भवनश्रुता किमन्ये पर्यादते स्म सोमेभिरश्विनाः पुत्रः कण्वस्य वामृषिर्गेर्भिर्वत्सो अविवृधत् आवाम् विप्रजिहावसे स्वस्तोमेभिरश्विना अरिप्रावृत्रहन्तपाता नो भूतम् मयो भुवा आयद्वाम् योषनारथमतिष्ठद्वाजिनी वसु विश्वान्यश्विना युगम् प्रतीतान्यगच्छतम् अतः सहस्र निर्निजारसेनायामस्विना मत्सो वाम् मधु मध्वचोसम् श्रीकाव्यः कविः गुरुमन्द्रापूरूपसो मनोतरारजीनाम् सोम् मे अश्विना विममभिमन्ये अनुषाताम् आलो विश्वान्यश्विना दत्तम् राधाम् सह्रजा ऋतम् न ऋत्यावतो मानो रीरथतम् निते यन्नादत्यापरावधि यद्वास्थो अध्यम्बरे अतः सहस्रनिर्निजारसेनायातमश्विना
यो वाम् ना सत्या बृहद्गेर्भिर्वत्सो अवी बृहत् तस्मै सहस्र निर्मितमिदम् धत्तम् घृतश्च्युतम् स्मादूर्जनम् घृतश्च्युतमस्वीनागच्छतम् युवाम् यो वाम् सुम्नाय दुष्टवद्वसूयाद्दानुनस्पति आनो गन्तम् निजादसेमम् स्तोमम् पुरुभुजा कृतम् नः सुश्रियो न रेमादातमभिष्टाजे आवाम् विश्वाभिरुतिभिः प्रियमेधाहूषत दालम् दामधरा नामस्वी नाजामाहूतिषु आनो गन्तम् अयो भुवास्वीनासम्भुवायुगम् यो वाम् विपन्यो धीतिभिर्गेर्भिर्वत्सो अवीवृधत् या विकण्वम् मेधादिथिम् याभिर्वसम् दसव्रजम् याभिर्गोसर्यमावतम् याभिर्नावतम् नरा याभिर्नरात्रसदस्युमावतम् कृत्वे धने भिष्वा अस्माङ्गस्विना प्रावतम् वाजसातये प्रभाम् सोमाजो गिरो बद्धन्तश्विना पुरत्रा वृत्रहन्तपातानो भूतम् पुरुस्पृहा त्रीणि पदान्यश्विनोः राविस्सान्तिगुहाः परः कवीरतस्य पद्माभिधर्वा जीवे बृहस्पति आनो नमस्विना युवम् वत्सस्य गन्धमवसे रास्मै यच्छतमृगम् पृथुच्छद्दिर्योजितम् जाहरादयः यदन्तरिक्षे यद्दिवि यत्पञ्चमानुषामनु ध्रम्णम् दद्धत्तवश्विना एवाम् दंसाम् शश्विना विप्रासः परिमामृजो ये वेत्कान्वस्य बोधनम् अयम् वाम् घर्म अश्विना सोमेन परिषिच्यते अयम् सोमो मधूमान् वाजिनी वसूजेन वृत्रम् जिगेदथः यदत्सु यद्वनस्पदौ यदोषदेषु पुरुदम् ससा कृतम् तेन माविष्टमश्विना यज्ञा सत्याभुरण्यथो यद्वा देवभिषज्जसाः अयम् वाम् वत्सो मदिभिर्न विन्दते हविष्मन्तम् हि गच्छतः आनो नमश्विनो ऋषिः सोमञ्चिकेत वामयाः आसोमम् मधुमत्तमम् घर्मम् सिञ्चादसर्वणि आनूनम् रघुवर्तनिम् रथम् तिष्ठासो अश्विना आवाम् सोमा इमे मम नभो न चुच्च वीरत यदद्यवाम् नासत्योऽर्थैराजुच्च वीमहि यद्वाणीभिरश्विने वेत्काण्वस्य बोधतम् यद्वाम् क्षीमाहाम् उत यद्वाम् दीर्घतमाजुभव पृथियद्वाहम् वैन्यः सादनेष्वेदेतथो अश्विना चेदलेथाम् जातम् छद्दिष्पा हुतनः परस्पा भूतम् जगत्त्वा हुतनस्त्वनूपा वर्तिस्तोकायतनजाजातम् यदिन्द्रेण सरथम् जातो अश्विना यद्वा वायुना भवतः समोकसा यदादित्येभिर्भिः स्वजोषसा यद्वा विष्णोर्विक्रमणे ऋतिष्ठत यदद्याश्विना वहम् हुवे जवाजसातये यत्प्रत्सु दुर्वणे सहस्रश्रेष्ठमश्विनो नवाः आनूनम् जातमश्विने माहव्यानी वाम् हिता इमे सोमासो अधि दुर्वसे यदा विमे गन्वेषु वामत यन्ना सत्यापराके अर्वाके अस्ति भेषजम् येन नूनम् विमदाय प्रचेतसा वत्सा निर्वत्साय यच्छतम्
अभुत्स प्रदेव्या साकं भ्रातारमश्विनोः या मद्देव्या मतिम् विधातिम् वज्रेभ्यः प्रबोधयोषो अश्विना प्रदेभिसूनृते महि प्रयज्ञहोतरा नृढक् प्रमदायश्रवो बृहत् यदूषो यासि भारुतानम् सूर्ये न रोचते आहाजमश्विनो रथो भर्तिर्यातिनृपायम् यदापीनासो अंसवो गावो न दुःख्रबूधभिः यद्वा वाणीरनूषदप्रदेवयन्तो अश्विनाः प्रद्युम्नाय प्रसवसेनृषाह्याय धर्मणे प्ररक्षाय प्रचेतसा यन्नूनम् धीभिरश्विना पितुर्योनाषीदसः यद्वा सुम्नेभिरुक्ष्या यत्सो दीर्घप्रसद्मनि यद्वादोरोचरे दिवः यद्वा समुद्रे अध्याकृते गृहे तायातमश्विना यद्वा यज्ञम् मनवे संविभिक्षसूरे वेत्रान्वस्य बोधतम् बृहस्पतिम् विश्वान् देवाहम् भो भगिन्द्रा विष्णोः अश्विना वासुकेशसा जान्वा अश्विना भुवे सुतम् ससा गृभे कृता ययोरस्ति प्रणः सख्यम् देवेष्वध्याप्यम् ययोरधि प्रजज्ञा सूरे सन्ति सूरयाः ज्ञस्याध्वरस्य प्रचेतसा स्वधाभिर्या विभवतः सौम्यम् मधु यदद्यास्विनावभाग्यत्प्राक् सोवाजिनीवसु यद्रक्यव्यन विदुर्वसे यदौ हुमे वामथागतम् यदन्तरिक्षे वदतः पुरुभुता यद्धेमे रोदसी अनु यद्वा स्वदाभिरधितिष्ठतो रथमदायातमश्विना स्वमग्ने व्रतपासि देवामध्येष्वा त्वम् यज्ञेष्वीड्याः त्वमाधिप्रदस्यो विदधेषु सहन्त्य अग्नेरधीरध्वराणाम् सत्त्वमस्मदवद्विषोजिजोधिजादवेदः अदेवीरग्ने अराधीः अन्दिजित्सन्तमहायज्ञम् मर्तस्य रिपोः नोपवेषिजातवेदः मर्तामर्त्यस्य ते भूरिणाम मनामहे विप्रासो जातवेदसः विप्रम् विप्रासो वसे देवम् मर्तासभूतयेः अग्निम् गेर्भिर्हवामहे आतेः वत्सो मनोजमत्परमाच्यः सधस्तात् अग्ने त्वाम् कामया गिरा पुरुद्राहि सदृङ्गशिविशो विश्वानुप्रभुः समत्सत्वा हवामहे समत्स्वग्निमवसेवाजयन्तो हवामहे वाजेषु चित्रराधनम् रत्नोऽभि कवीर्यो अध्वरेषु सदाच्छो दानम् यश्च सत्सि स्वाञ्चाग्नेऽन्वम् विप्रयस्वास्मभ्यम् च सौभगमाय जस्व भद्रम् न अपि वातयमनाः ओ हरिः ओ इन्द्रोमपादमोमदस्सविष्ठचेतति येनाहम् सिञ्जात्रिगम् समीमहे येनादसग्भवद्रीगम् वेपयन्तम् स्वर्णरणम् येना समुद्रमाविधातमीमहे येन सिन्धुम् महीरपोरताङ्गिव प्रचोदयाः
अन्नामृतस्य जातभेतमीमहे इमां स्तोमानभिहृताये घृतन्न भूतमद्रिवः येनानु सद्यवोजसा वपक्षीथ इमञ्जूढस्व गिर्वनस्स भुद्रजीव बिन्वते इन्द्रविश्वाभिरुतिभिर्वपक्षीथ यो नो देवः परापतस्य हेत्वरा च वामहे दिवो न वृष्टिम् प्रथयन्तु वपक्षीथ अपक्षुरस्य केतव उदवज्रोगवस्योः यदस्तु ज्योतरोदसी अवर्धयत् यदि प्रवृद्धतत्पदे सहस्रम् महिषाम् अघाः आदित्य इन्द्रियम् महिप्रवावृधे इन्द्रस्योजस्य रश्मिर्निर्दधानमोषधि अभ्यर्वणेव सासहि प्रवावृधे इयम् तरिन्द्रियापति धीरे धिरवीयसि सपर्यन्ती पुरप्रियामिनी तजित् गर्भो यज्ञस्य देवयःकृतम् पुनीत आनुषक् स वैरिन्द्रस्य वा वृधे मिमी तजित् सर्वमित्रस्य प्रथरिन्द्रस्वमस्य पीतये राजीवासीव सुन्वते मिमी तजित् यम् विप्राभुक्थवाघतो विप्रमन्दुराजवाः ृतन्नभिप्रासन् ऋतस्य यत् उदस्वराजे सोमीन्द्रायजीयत् पुरप्रशस्तभूतज ऋतस्य यत् अभिवह्नाय भूतजे नो रथप्रशस्तये न देवविव्रताहरी ऋतस्य यत् यत् सोममिन्द्रविष्णभिजद्वाघतृषाप्ये यद्वासुमन्दसेन्दुभिः यद्वा चक्रपरापति समुद्रे अधिमन्दसे अस्माकमित्सुतेरनासमिन्दुभिः यद्वादिशुन्वतो मृतो यजमानस्य सत्पदे गुप्ते वाजस्य रञ्जसिसमिन्दुभिः एवम् देवम् वोपास इन्द्रमिन्द्रम् गृणीषणि अथा यज्ञाय दुर्वणेर्जानुः यज्ञेभिर्यज्ञवाघसम् सोमेभिः सोभपातमम् होत्राभिरिन्द्रम् वा पृथिव्यानसुः महीरस्य प्रणीतयः पूर्वीरुतप्रशस्तयः विश्वावसो निरासुषेव्यानसोः इन्द्रम् मृद्राजगन्धर्वे देवासो दधिरे पुरः इन्द्रम् वाणीरनूषता समुदसे महान्तम् महिनावजयम् सोमेभिर्भवनश्रुतम् अर्कैरभिप्रणोदमसमुदसे अजनम् विक्तो रोदसीरान्तरिक्षाणि वज्रिणम् अमालिदस्य ऋत्विशेषमोजसः यदिन्द्रवृतनाद्ये देवास्वादधिरे पुरः आदित्ये हर्यदा हरीव वक्षतो यदा वृत्रम् न देवृतम् सवसा वज्रिन्नवधीः आदित्ये हर्यदा हरीव वक्षतो यदा ते विष्णुरोजसात्रीणि पदावीचक्रमे आदित्ये हर्यदा हरीव वक्षतो यदा ते हर्यदा हरीवा वृधाते दिवे दिवे आदित्ये विश्वाभुवनानि मेमिरे यदा ते मारु देवृषस्तुभ्यमिन्द्रनिरेभिरे आदित्ये विश्वाभुवनानि मेमिरे यदा सूर्यमहम् दिवि शुक्रम् ज्योतिरहारयः आदित्ये विश्वाभुवनानि मेमिरे इमाम् तरेन्द्रविप्रयत्ति
यामिम् पदे बभिभ्रतीम् प्राध्वरे यदस्य धामानि प्रियेतानि शीलासो अस्वरन् नाभायज्ञस्य दोहा प्राध्वरे सुवीर्यम् स्वस्यम् सुखोजामिन्द्रदधिरः होदेव पूर्वचित्तये प्राध्वरे इन्द्रस्तुतेजसो मे शुक्रम् पुनीतमुख्यम् यजे वृद्धस्य दक्षसो महाधिरः सप्रथमेम् यो मणिदेवानाम् सदने वृधः सुपारस्वश्रवस्तमः समप्सुजित् तमः मेवाजसादज इन्द्रम् भराय सुष्मिनम् ृजेन्द्रगर्वणो राधिः क्षरजुन्वदः मन्दालो अस्य वर्गिलो विराजसि नूनन्तदिन्द्रदद्धिलो यत्वा सुन्वन्त धीमहे रजिन्नश्चित्रमाभरा स्वर्विदम् सोदायत्ते विदर्शनिरधि प्रदर्थयद्गिराः भजा जिवानो रोगते जुषन्तयत् प्रत्नवज्रनजागिरश्रुधीज ऋतुर्गमम् मदे मदेवक्षिता कृत्वाने क्रीडनन्दश्च लोटृता बोधप्रपदा यदीः अजाधियाय गुच्छते पदर्दिवः कुतोपदेर्यगुच्छते कृष्णीनामे गयिध्वसि नमो वृधैरवस्युभिः सुतेरना सुगना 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 सुगना